प्रधानमंत्री नरेंद्र मोदी अद्य पुणे नगरे मेट्रो रेल यानाय प्रदर्शयिष्यति हरितध्वजाम्। नागरविकासाय आवासस्य च विभिन्नानां विकासपरियोजनानाम् अपि कुर्यात् उद्घाटनं शिलान्यासं च। लोकमान्य तिलक राष्ट्रीय पुरस्कारेण अपि सम्मानितः भविष्यति मोदी। लोकसभायाम् अद्य दिल्ली सम्बद्धम् अध्यादेश संशोधन विधेयकं प्रस्तोष्यते। विपक्षि संघटनस्य इंडिया इत्यस्य भविष्यति प्रथमा परीक्षा। महाराष्ट्रस्य ठाणे इत्यत्र महती दुर्घटना। शाहपुर समीपे गर्डर लॉन्चिंग इति संयंत्रस्य पतनेन 15 जनाः मृताः, 4 च व्रणिताः। कतिपयाः अधुनापि स्युः अवकरे निमज्जिताः। गुजरातस्य गांधीनगरे G20 शक्तीकरण शिखर सम्मेलनम् अद्य आरभते। केन्द्रीय महिला बाल विकास मन्त्रिपदासीना स्मृति ईरानी करिष्यति उद्घाटनम्। महिलानां नेतृत्वे विकासं सुनिश्चेतुं भविष्यति मन्थनम्। पृथ्वीं परिक्रम्य चंद्रमसं प्रति गच्छत् अस्ति चंद्रयान तृतीयम्। इसरो संघटनेन ट्रांसलूनर इत्यत्र कक्षायां स्थापनस्य कृता सूचना। चंद्रमसः कक्षाप्राप्तये केवलं 6 दिनानि अपेक्षितानि इति। राजस्थाने संघर्षयुतायां विधिव्यवस्थायां भाजपा दलस्य विरोधप्रदर्शनम्। जयपुरे अद्य नैव सहिष्यते राजस्थानम् इति अभियानान्तर्गतं सचिवालयं परितः भवेत् विरोधप्रदर्शनम्। हरियाणा राज्यस्य मेवात जनपदे धार्मिक यात्रावसरे विहितायाः हिंसायाः अनन्तरं नूह स्थाने अवरुद्धा अन्तर्जाल सेवा। गुरुग्राम फरीदाबाद जनपदयोः सर्वशिक्षण संस्थाः अद्य स्थास्यन्ति पिनद्धाः। भारत वेस्ट इंडीज दलयोः मिथः अद्य क्रीडिष्यते। एकदिवसीय श्रृंखलायाः अन्तिमक्रीडा। 1-1 इति समानं क्रीडा जयानन्तरं दले श्रृंखलां जेतुं यतिष्येते। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य पुणे मेट्रो रेल यानस्य प्रथमचरणात्मकं खण्डं हरितध्वज प्रदर्शन पुरस्सरम् उद्घाटयिष्यति। एतत् खण्डं फोगेवाड़ी स्थात्रतः सिविल कोर्ट गरवारे कॉलेज स्थात्रं ततः च रूबी हॉल क्लिनिक स्थात्रं यावत् सञ्चालितं स्यात्। ध्येयं यत् प्रधानमंत्री 7 वर्षपूर्वम् एतस्याः परियोजनायाः आधारशिलां स्थापितवान् आसीत्। मेट्रो रेल यानस्य एतेन खण्डेन पुणे नगरस्य महत्वपूर्णानि स्थलानि यथा शिवाजीनगर, सिविल कोर्ट, पुणे नगर निगम कार्यालय, पुणे RTO, पुणे रेल स्थात्राणि च योजिष्यन्ते। सममेव प्रधानमंत्री मोदी प्रधानमंत्री आवास योजनायाः अन्तर्गतं निर्मितानाम् आवासानाम् उद्घाटनं कृत्वा लाभार्थिभ्यः प्रदास्यति। कतिपयगृहाणाम् आधारशिलाम् अपि स्थापयिष्यति। तत्र अन्येषु अनेकेषु कार्यक्रमेषु प्रधानमन्त्रिणः प्रतिभागिता कार्यक्रमः अस्ति। एतदतिरिच्य प्रधानमंत्री तत्र पुणे नगरस्थे आरक्षि मुख्यालये पुणेवासिनः अपि संबोधयिष्यति। अत्रान्तरे प्रधानमंत्री तावत् पुणे नगरे लोकमान्य तिलक राष्ट्रीय पुरस्कारेण सम्मानयिष्यते। एतत् सम्माननं प्रतिवर्षम् अगस्त मासस्य प्रथमे दिनाङ्के लोकमान्य तिलकवर्यस्य पुण्यतिथौ प्रदीयते। संसदः प्रावृट्सत्रे अद्य अनेकानि विधायिकार्याणि सूचीबद्धानि सन्ति। लोकसभायाम् अद्य ऐषमः दिल्ली राष्ट्रीय राजधानी राज्यक्षेत्र शासन संशोधन विधेयकं प्रस्तोष्यते। एतस्य विधेयकस्य रोधनार्थं दिल्ली मुख्यमंत्री अरविंद केजरीवालः विपक्षनेतॄणां समर्थनम् अभियाचितवान् अस्ति। अद्यैव तावत् लोकसभायाम् ऐषमः जन्म मृत्यु पंजीकरण संशोधन विधेयकम् अपि उपस्थापयिष्यते।
तत्रैव उच्चसदने अर्थात राज्यसभायाम् अद्य ऐषमः अधिवक्तृ संशोधन विधेयकं समेत्य अन्यानि अपि विधेयकानि उपस्थापयिष्यन्ते। इतः पूर्वं संसदि गतदिने अपि विपक्षिदलानां कोलाहलः यथा पूर्वमेव आचरितः। संसदः द्वयोः सदनयोः कार्यजातं पुनः पुनः बाधितं गतम्। Their mentality when the government is ready to discuss Manipur, when the government has already acceded to the sense of the house that there should be a discussion on Manipur, they have already spoiled, sir, 9 days, 9 important days of the house. 9 days the country is watching that this debate could have happened on the first day itself. Government had agreed for it in the all-party meeting. महाराष्ट्रस्य ठाणे इत्यत्र महती दुर्घटना दुरापन्ना। शाहपुर समीपे गर्डर लॉन्चिंग इति संयंत्रस्य पतनेन 15 जनाः मृताः, 4 च व्रणिताः जाताः। कतिपयाः जनाः तत्र अधुनापि अवकरे निमज्जिताः स्युः। भारतस्य G20 इत्येतस्य समूहस्य अन्तर्गतम् अद्य प्रभृति गान्धीनगरे शक्तीकरणशिखरसम्मेलनं समारप्स्यते। केन्द्रीय महिला बाल विकास मन्त्रिपदासीना स्मृतिः ईरानी एतत् शिखरसम्मेलनम् उद्घाटयिष्यति। उद्घाटनसत्रे ऐषमः G20 शक्तीकरणकार्यसूचेः प्रमुखाः परिणामाः घोषयिष्यन्ते। एतत् शिखरसम्मेलनं महिलानां नेतृत्वे विकासेन क्रियमाणे सतत समावेशी समाधानाधारे वैश्विकार्थिक प्रगतेः सुनिश्चयन विषये केन्द्रितं स्यात्। अत्र G20 समूहदेशानां सदस्याः, आमन्त्रितानाम् अतिथिदेशानां, अन्ताराष्ट्रियसङ्घटनानां च प्रतिनिधयः, सहैव वैश्विकविशेषज्ञनीतिनिर्मातारः, अन्यहितधारकाः च सहभागितां करिष्यन्ति। सम्मेलनस्य उद्देश्यं G20 समूहदेशानां मध्ये वैयक्तिकक्षेत्रेषु महिलानां नेतृत्व शक्तीकरणप्रक्रियायाः विकासः अस्ति। भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य वैज्ञानिकाः चन्द्रयानं 3 इत्येतत् उपग्रहं पृथ्वीकक्षातः चन्द्रमसं प्रति सम्प्रेषितवन्तः। वैज्ञानिकाः उक्तवन्तः यत् चन्द्रयानं 3 पृथिव्याः परिक्रमां पूरितवत् अथ एतत् चन्द्रमसं प्रति याति। अगस्त मासस्य 5म्यां तिथौ एतत् यानं चन्द्रकक्षायां प्राप्स्यति। ततः च अगस्त मासस्य 23 दिनाङ्के चन्द्रभूमौ अवतरिष्यति। एतस्य चन्द्राभियानस्य मुख्यम् उद्देश्यं चन्द्रयानस्य चन्द्रधरायां सुरक्षितम् अवतारणम् अस्ति इति। राजस्थानस्य विधिव्यवस्थायां पुनः प्रश्नचिह्नानि उत्थापितानि। भीलवाड़ास्थले छात्रया सह अभद्रतानन्तरं तत्र स्थितिः संघर्षपूर्णा सञ्जाता। अत्रान्तरे भाजपादलेन पुनः गहलोतप्रशासनम् आलक्ष्य वाक्प्रहारः कृतः। भाजपादलेन उक्तं यत् 24 होरासु राजस्थाने विधिव्यवस्थासम्बद्धाः 21 दुर्घटनाः दुरापादिताः। एतन्निभां चिन्ताकुलां विधिव्यवस्थां निध्याय भाजपादलं राज्ये गहलोतप्रशासनस्य विरोधे राजस्थानसचिवालयं गमिष्यति, यत्र प्रभूतसंख्यायां दलस्य कार्यकर्तारः सम्मिलिताः भविष्यन्ति। दिल्ल्यां जवाहरलाल नेहरू क्रीडाङ्गणे गतसायं राष्ट्रिय स्वयंसेवक संघस्य वरिष्ठप्रचारकस्य मदनदास देवीवर्यस्य श्रद्धाञ्जलिसभायाम् अनेके राजनीतिक्षेत्रीयाः गणमान्याः समुपस्थिताः आसन्। सहैव सहस्राधिकाः भाजपादलस्य कार्यकर्तारः, राष्ट्रिय स्वयंसेवक संघस्य च स्वयंसेवकाः सम्मिलिताः अभवन्। अवधातव्यं यत् दीर्घकालात् अस्वस्थस्य मदनदासवर्यस्य निधनं बेङ्गलूरु महानगरे वयसः 81तमे वर्षे अभवत्। श्रद्धांजलि कार्यक्रमेऽस्मिन् केन्द्रीय रक्षामन्त्री राजनाथसिंहः उक्तवान् यत् मदनदासवर्यः 6 दशकेभ्यः संघप्रचारकः आसीत्। लगातार 6 दशक तक उन्होंने राष्ट्रीय स्वयंसेवक संघ के प्रचारक के रूप में अपनी बहुत ही सफल और सार्थक भूमिका का निर्वाह किया। और मैं यदि कहूं कि मदनदास जी राष्ट्रीय विचारधारा के प्रमुख चिंतक थे, वहीं पर एक समाज सेवक के रूप में भी उन्होंने अपने जीवन में अपनी भूमिका का निर्वाह किया है।
श्रद्धांजलि कार्यक्रमे भाजपा दलस्य राष्ट्रीय अध्यक्षः जेपी नड्डाः अपि मदनदास देवीवर्यस्य जीवनं देशसेवाभरितम् इति उक्तवान्। अथ च उक्तवान् यत् लक्षशः कार्यकर्तारः मदनदासवर्यस्य जीवनद्वारा प्रेरणां प्राप्तवन्तः इति। लाखों कार्यकर्ता मदनदास जी के व्यक्तित्व से प्रभावित होकर के एक जीवन लक्ष्य लेकर के उन्होंने समाज जीवन में अपने आप को लगाया। यह मदनदास जी की खूबी थी। जहाँ तक उनके स्वभाव का सवाल था, वो बहुत ही सरल, बहुत ही सहज, बहुत ही कोमल और अपने लिए बहुत ही कठोर थे। हरियाणा राज्यस्य मेवात क्षेत्रे धार्मिक यात्राम् आलक्ष्य समुदायद्वयमध्ये संघर्षः दुरापादितः। अत्रान्तरे सुरक्षाकर्मिद्वयं निधनम् उपगतम्। हिंसानन्तरं तत्र नूहस्थले अन्तर्जालसेवा निरुद्धा। सुरक्षास्थितिः ध्यात्वा गुरुग्राम फरीदाबादयोः अद्य विद्यालयाः, महाविद्यालयाः, अन्यानि शिक्षणसंस्थानि च पिनद्धानि स्थास्यन्ति। नाइजर देशे प्रशासनस्य परिवर्तनानन्तरं सत्तारूढाः नेतारः आरोपितवन्तः यत् अपदस्थेन प्रशासनेन राष्ट्रपतेः मोहम्मद बज़ौम इत्यस्य मुक्त्यर्थं फ्रांस देशः राष्ट्रपति भवनमालक्ष्य प्रहाराय अधिकृतः आसीत्। कर्नल पदासीनः अमादौ अब्द्रमाने इत्येषः उक्तवान् प्रधानमन्त्रित्वेन कार्यरतः तात्कालिकः विदेशमन्त्री हसौमी मसूदौ इत्येषः उक्तसन्दर्भे स्वीकृतिपत्रं हस्ताक्षरितवान् आसीत्। तत्रैव फ्रांस देशस्य विदेशमन्त्रिपदासीना कैथरीन कोलोना फ्रांस देशम् आलक्ष्य उक्तवान् मिथ्यारोपान् निराकृतवती। भारत वेस्टइंडीज दलयोः मिथः एकदिवसीय श्रृंखलायाः अन्तिमक्रीडा अद्य त्रिनिदादे क्रीडिष्यते। श्रृंखला अधुना समानाङ्कत्वं भजते। एतस्यां स्थितौ अद्यतनी क्रीडा निर्णायिका भविष्यति। अत्र दलद्वयमपि श्रृंखलां जेतुं सर्वथा यतिष्येते। मॉस्को नगरे दुरापादिते ड्रोनाक्रमण प्रत्युत्तरे यूक्रेन देशस्य क्रिवीरीह नगरमालक्ष्य रूसेन आक्रमणं कृतं, यत्र 6 जनाः मृताः, 75 जनाः च व्रणिताः जाताः। एतत् आक्रमणं यूक्रेन देशस्य राष्ट्रपतेः व्लादिमीर् ज़ेलेन्स्की इत्येतस्य गृहनगरे क्रिवीरीह इत्यत्र दुरापादितं गतं। तावत् राष्ट्रपतिः ज़ेलेन्स्की आक्रमणे नष्टानां भवनानां दृश्याङ्कनं सामाजिकसञ्जालेषु प्रकाशितवान्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।